ॐ नमो भगवते वासुदेवाय। नवमः स्कन्धः। अथ चतुर्थोऽध्यायः। श्रीशुक उवाच। न भागो न भगापत्यं यं ततं भ्रातरः कविं यविष्ठं व्यभजन्तायं ब्रह्मचारिणमागतं। भ्रातरो भाङ्क्त किं मह्यं भजाम पितरं तव। त्वां ममार्यास्तथा भाङ्क्षुर्मा पुत्रक तदादृथाः। इमे अङ्गिरसः सत्र मासतेद्य सुमेधसः। षष्ठं षष्ठमुपेत्याह कवे मुह्यन्ति कर्मणि। तास्त्वं संशयसूक्ते द्वे वैश्वदेवे महात्मनः। ते स्वर्यन्तो धनं सत्र परिशेषितमात्मनः। दास्यन्ति तेऽथ तान् गच्छ तथा स कृतवान् यथा। तस्मै दत्त्वा ययुः स्वर्गं ते सत्र परिशेषितं। तं कश्चित् स्वीकरिष्यन्तं पुरुषः कृष्णदर्शनः। उवाचोत्तरतोऽभ्येत्य ममेदं वास्तुकं वसु। ममेदं ऋषिभिर्दत्तमिति तर्हि स्म मानवः। स्यान्नौ ते पितरिप्रश्नः पृष्टवान् पितरं तथा। यज्ञवास्तुगतं सर्वमुच्छिष्टं ऋषयः क्वचित्। चक्रुर्विभागं रुद्राय स देवः सर्वमर्हति। नाभागस्तं प्रणम्याह तवेश किल वास्तुकम्। इत्याह मे पिता ब्रह्मन् शिरसा त्वां प्रसादये। यत्ते पिता वदद्धर्मं त्वं च सत्यं प्रभाससे। ददामि ते मन्त्रदृशे ज्ञानं ब्रह्म सनातनम्। गृहाण द्रविणं दत्तं मत्सत्रे परिशेषितम्। इत्युक्त्वान्तर्हितो रुद्रो भगवान् सत्यवत्सलः। य एतत् संस्मरेत् प्रातः सायं च सुसमाहितः। कविर्भवति मन्त्रज्ञो गतिं चैव तथात्मनः। नाभागादम्बरीशो भून् महाभागवतः कृति। नास्पृशद्ब्रह्मशापोऽपि यं न प्रतिहतः क्वचित्। राजोवाच भगवन् श्रोतुमिच्छामि राजर्षेस्तस्य धीमतः। न प्राभूत् यत्र निर्मुक्तो ब्रह्मदण्डो दुरत्ययः। श्रीशुक उवाच। अम्बरीशो महाभागः सप्तद्वीपवतीं महीम् अव्ययां च श्रियं लब्ध्वा विभवं चातुलं भुवि। मेनेति दुर्लभं पुंसां सर्वं तत्स्वप्नसंस्तुतं। विद्वान् विभवनिर्वाणं तमो विशति यत्पुमान्। वासुदेवे भगवति तद्भक्तेषु च साधुषु प्राप्तो भावं परं विश्वं येनेदं लोष्टवत् स्मृतम्। स वै मनः कृष्णपदारविन्दयोर्वचांसि वैकुण्ठगुणानुवर्णने। करौ हरिर्मन्दिरमार्जनादिषु श्रुतिं चकाराच्युतसत्कथोदये। मुकुन्दलिङ्गालयदर्शने दृशौ तद्भृत्य गात्रस्परशेऽङ्गसङ्गमम्। घ्राणं च तत्पादसरोजसौरभे
श्रीमत्तुलस्या रसनां तदर्पिते। पादौ हरेः क्षेत्रपदानुसर्पणे शिरो ऋषिकेशपदाभिवन्दने। कामं च दास्येन तु कामकाम्यया यथोत्तमश्लोकजनाश्रयारतिः। एवं सदा कर्मकलापमात्मनः परेधियज्ञे भगवत्यधोक्षजे। सर्वात्मभावं विदधन्महीमिमां तन्निष्ठविप्राभिहितः ससासः। ईजे स्वमेधैरधियज्ञमीश्वरं महाविभूत्योपचिताङ्गदक्षिणैः। ततैर्वसिष्ठासितगौतमादिभिर्धन्वन्यभिस्रोतमसौ सरस्वतीम्। यस्य क्रतुषु गीर्वाणैः सदस्या ऋत्विजो जनाः तुल्यरूपाश्चानिमिषा व्यदृश्यन्त सुवाससः। स्वर्गो न प्रार्थितो यस्य मनुजैरमरप्रियः शृण्वद्भिरुपगायद्भिरुत्तमश्लोकचेष्टिताम्। समर्धयन्ति तान् कामाः स्वराज्यपरिभाविताः दुर्लभानापि सिद्धानां मुकुन्दं हृदि पश्यतः। स इत्थं भक्तियोगेन तपोयुक्तेन पार्थिवः स्वधर्मेण हरिं प्रीणन् संगान् सर्वाञ्छनैर्जहौ। गृहेषु दारेषु सुतेषु बन्धुषु द्विपोत्तमस्यन्दनवाजिपत्तिषु अक्षय्यरत्नाभरणायुधादिष्वनन्तकोशे स्वकरोदसन्मतिम्। तस्मा अदाधरिश्चक्रं प्रत्यनीकभयावहम् एकान्तभक्तिभावेन प्रीतो भृत्याभिरक्षणम्। आरिराधयिषुः कृष्णं महिष्यातुल्यशीलया युक्तः संवत्सरं वीरो दधार द्वादशी व्रतम्। व्रतान्ते कार्तिके मासि त्रिरात्रं समुपोषितः स्नातः कदाचित् कालिन्द्यां हरिं मधुवनेर्चयत्। महाभिषेकविधिना सर्वोपस्करसम्पदा अभिषिच्याम्बराकल्पैर्गन्धमाल्यार्हणादिभिः। तद्गतान्तरभावेन पूजयामास केशवम्। ब्राह्मणाश्च महाभागान् सिद्धार्थानपि भक्तितः गवां रुक्मविषाणीनां रूप्याङ्घ्रीणां सुवाससां पयः शीलवयो रूप वत्सोपस्करसम्पदाम्। प्राहिणोत्साधु विप्रेभ्यो गृहेषु निर्बुधानि षट् भोजयित्वा द्विजानग्रे स्वाद्वन्नं गुणवत्तमं लब्धकामैरनुज्ञातः पारणायोपचक्रमे। तस्य तर्ह्यतिथिः साक्षात् दुर्वासा भगवानभूत्। तमानर्चातिथिं भूपः प्रत्युत्थानासनार्हणैः ययाचे व्यवहाराय पादमूलमुपागतः प्रतिनन्द्य स तद्याच्यां कर्तुमावश्यकं गतः।
निममज्ज बृहध्यायन् कालिन्दी सलिले शुभे मुहूर्तार्धावशिष्टायां द्वादश्यां पारणं प्रति चिन्तयामास धर्मज्ञो द्विजैस्तद्धर्मसङ्कटे ब्राह्मणातिक्रमे दोषो द्वादश्यां यदपारणे यत्कृत्वा साधु मे भूया दधर्मो वा न मां स्पृशेत् अम्भसा केवलेनाथ करिष्ये व्रतपारणं प्राहुरभक्षणं विप्रा ह्यसितं नासितं च तत् इत्यपः प्रास्य राजर्षिश्चिन्तयन्मनसाच्युतं प्रत्यचष्ट कुरुश्रेष्ठ द्विजागमनमेव सः दुर्वासा यमुनाकूलात् कृतावश्यक आगतः राज्ञाभिनन्दितस्तस्य बुबुधे चेष्टितं धिया मन्युना प्रचलद्गात्रो भ्रुकुटिकुटिलाननः बुभुक्षितश्च सुतरां कृताञ्जलिमभाषत अहो अस्य नृशंसस्य श्रियोन्मत्तस्य पश्यत धर्मव्यतिक्रमं विष्णो रभक्तस्येषमानिनः यो मामतिथिमायात मातिथ्येन निमन्त्र्य च अदत्वा भुक्तवांस्तस्य सद्यस्ते दर्शये फलम् एवं ब्रुवाण उत्कृत्य जटां रोषविदीपितः तया स निर्ममे तस्मै कृत्यां कालानलोपमां तामापतन्तीं ज्वलति मसीहस्तां पदाभुवं वेपयन्तीं समुद्वीक्ष्य न चचालपदान् नृपः प्राग्दिष्टं भृत्य रक्षायां पुरुषेण महात्मना ददाह कृत्यां तां चक्रं क्रुद्धा हिमिव पावकः तदभिद्रवदुद्वीक्ष्य स्वप्रयासं च निष्फलं दुर्वासा दुद्रुवे भीतो दिक्षुप्राणपरीप्सया तावन्वधावाद्भगवद्रथाङ्गं दावाग्निरुद्धूतशिखो यथाहिं तथानुशक्तं मुनिरीक्षमाणो गुहां विवेक्षुः प्रससारमेरोः दिशो नभक्ष्मां विवरान् समुद्रान् लोकान् सपालांस्त्रिदिवं गतः सः यतो यतो धावति तत्र तत्र सुदर्शनं दुष्प्रसहं ददर्श अलब्धनाथः स यदा कुतश्चित् सन्त्रास्तचित्तो रणमेषमाणः देवं विरिञ्चं समगाद्विधातस्त्राह्यात्मयोने जिततेजसो माम् ब्रह्मोवाच स्थानं मदीयं सह विश्वमेतत् क्रीडावसाने द्विपरार्धसंज्ञे भ्रूभङ्गमात्रेण हि सन्दिधक्षोः कालात्मनो यस्य तिरो भविष्यति अहं भवो दक्षभृगुप्रधानाः प्रजेशभूते ससुरेश मुख्याः सर्वे वयं यन्नियमं प्रपन्ना मूर्ध्न्यर्पितं लोकहितं वहामः प्रत्याख्यातो विरिञ्चेन
विष्णुचक्रोपतापितः दुर्वासाः शरणं यातः सर्वं कैलासवासिनम्। श्रीरुद्र उवाच वयं न तात प्रभवाम भूम्नि यस्मिन् परेण्येऽप्यजीवकोशाः भवन्ति काले न भवन्ति हीदृशाः सहस्रशो यत्र वयं भ्रमामः। अहं सनत्कुमारश्च नारदो भगवानजः कपिलोपान्तरतमो देवलो धर्म आसुरिः मरीचिप्रमुखाश्चान्ये सिद्धेशाः पारदर्शनाः विदामन वयं सर्वे यन्मायां माययावृताः। तस्य विश्वेश्वरस्येदं शस्त्रं दुर्विषहं हिनः तमेव शरणं याहि हरिस्ते संविधास्यति। ततो निराशो दुर्वासाः पदं भगवतो ययौ वैकुण्ठाख्यं यदध्यास्ते श्रीनिवासः श्रियासः। सन्दैह्यमानो जितशस्त्रवह्निना तत्पादमूले पतितः स वेपथुः आहाच्युतानन्द सदीप्सितः प्रभो कृतागसम्मावहि विश्वभावन। अजानता ते परमानुभावं कृतं मयाघं भवतः प्रियाणां विधेहि तस्यापचितिं विधातर्मुच्येतयन्नाम्न्युदिते नारकोऽपि। श्रीभगवानुवाच अहं भक्तपराधीनो ह्यस्वतन्त्र इव द्विज साधुभिर्ग्रस्तहृदयो भक्तैर्भक्तजनप्रियः नाहमात्मानमाशासे मद्भक्तैः साधुभिर्विना श्रियं चात्यन्तिकीं ब्रह्मन् येषां गतिरहं परा। ये दारागारपुत्राप्तान् प्राणान् वित्तमिमं परं हित्वा मां शरणं याताः कथं तांस्त्यक्तुमुत्सहे। मयि निर्बद्धहृदयाः साधवः समदर्शनाः वशीकुर्वन्ति मां भक्त्या सत्स्त्रियः सत्पतिं यथा। मत्सेवया प्रतीतं च सालोक्यादिचतुष्टयं नेच्छन्ति सेवया पूर्णाः कुतोऽन्यत्कालविद्रुतं। साधवो हृदयं मह्यं साधूनां हृदयं त्वहं मदन्यत्ते न जानन्ति नाहं तेभ्यो मनागपि। उपायं कथयिष्यामि तव विप्रशृणुष्व तत् अयं ह्यात्माभिचारस्ते यतस्तं यातु वै भवान्। साधुषु प्रहितं तेजः प्रहर्तुः कुरुते शिवं तपो विद्या च विप्राणां निःश्रेयसकरे उभे। ते एव दुर्विनीतस्य कल्पेते कर्तुरन्यथा। ब्रह्मस्तद्गच्छ भद्रं ते नाभागतनयं नृपं क्षमापय महाभागं ततः शान्तिर्भविष्यति। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धेऽम्बरीशचरिते चतुर्थोऽध्यायः। श्रीकृष्णार्पणमस्तु।